तासि त्वमेव सर्वं कल्पितं ब्रह्मासि दात्मासि नित्यमृतं वच मे सत्यं वच मे अवत्वं माम् अवक्तारम् अवश्रोतारम् अवदातारम् अध्वाता अवाधरातात सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयो सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तिष्ठति सर्वं जगदिदं त्वयैलयमेषति सर्वं ब्रह्मात्मं ब्रह्मभूर्भुवस्वरं गणादेव पूर्वोच्चार्य वर्णादेस्तदनन्तरं स्वाहा परतरः अर्धेर्दुलसितं तारेण रुद्धम् एततं मनुष्यरूपं पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार शान्तरूपं बिन्दुरुत्तररूपं नादसन्धानं संहिता सन्देशैषा गणेश विद्या गणकऋषेण गायत्री छन्दा गणपतिर्देव